करी ओम द्रीं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनी श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मिताभिरण्यप्राकारा आर्द्राञ्ज्वलन्तीं दत्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासाय सदाज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीं मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्तव वृक्षोदबिल्वः अस्य फलानि तपसानुदन्तु मायास्तरायास्य बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुराधर्षामित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसा काममागोतिं भात्य सत्यमशीमहि पशूनां रूपरताय यशः कर्दमेन प्रजा भूतामयि सम्भव कर्दम श्रियं भासे मे कुले मातरं पद्ममालिने नापसृजन्तु स्निग्धानि जिह्वे तव समे गृहे निचधीरिं मातरं श्रियं भासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्राय करिणीं दष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभु गङ्गावो दाशोऽश्वान् इन्द्रेयं पुरुषाः वायुया दाज्यमन्वः सूक्तं पञ्चदशरथं च श्रीरामः सततं जपेत् ॐ श्री च ते लक्ष्मी च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि